देवस्य धीमहि धियो यो न प्रचोदयात् शुद्ध्योदकेन स्नापयामि रुद्रादिदेवताभ्यो नमः शिव शिव शम्भुराज्ञाय प्रवर्तमानस्य आद्य ब्रह्मणा द्वितीय परार्धे शेत्वरः कल्पे वैवस्वतयोगे प्रथम पादे जम्बूदीपे भरतखण्डे भरतवर्षे मेरूर्दक्षिण दिग्भागे श्रीशैलस्य पश्चिमकर्णाटकदेशे व्यवहारिके चान्द्रमानेन षष्टिसंवत्सराणां मध्ये नवनामसंवत्सरे पुष्यमाघमासे वास्तुदेवताभ्यो नमः प्रतिष्ठापनपूर्वक ओम दुरितक्षयकारकः दोषपूरितपूजां करिष्ये वास्तुदोषपूजां करिष्ये आयदोषपूजां करिष्ये षड्दोषपूजां करिष्ये दोषपूरितपूजां करिष्ये नवग्रहदेवताभ्यो नमः मृत्युञ्जय देवताभ्यो नमः वास्तुदेवताभ्यो नमः क्षेत्रपालकदेवताभ्यो नमः कुलदेवताभ्यो नमः सर्वदेवताभ्यो नमः यज्ञपुरुषायै नमः नानाविधपरिमळपुष्पं समर्पयामि रुद्रादिदेवताभ्यो नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् उन्गर्कमणि अग्ने नमः ताकि हैं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा तन्नो दन्ति प्रचोदयात् विदं नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा तन्नो दन्ति प्रचोदयात् विदं नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा तन्नो दन्ति प्रचोदयात् विदं नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा तन्नो दन्ति प्रचोदयात् विदं नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा।